श्री गणेशाय नमः। प्राचां रक्षतु हेरं पाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरं पाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरं पाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं संपूर्णम्। श्री गणेशाय नमः।
प्राचां रक्षतु हेरं भाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैरुत्यां पार्वतीसुत। प्रतिचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदिचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरं भाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैरुत्यां पार्वतीसुत। प्रतिचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदिचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरं भाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैरुत्यां पार्वतीसुत। प्रतिचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदिचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरं भाश्चाग्नेयामग्नितेजस याम्यां लंबोदरो रक्षैर्नैरुत्यां पार्वतीसुत।
प्रतीचां वक्रतुंडस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुंडस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुंडस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं सम्पूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुंडस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः।
ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्रीगणेशदुर्गस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः।
पठेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदेचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदेचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्रीगणेशदुर्गस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। प्राचां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदेचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्।
प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरद प्रभु उदेचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरद प्रभु उदेचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्रीगणेशदुर्गस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरद प्रभु उदेचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत।
प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं सम्पूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतिचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदिच्चां गणपः पातु ईशान्यामीश नन्दनः।
रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हे रम्भस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हे रम्भस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हे रम्भस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः।
क्षेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्।
प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं सम्पूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत।
प्रतीचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुंडस्तु वायव्यां वरद प्रभु उदीचां गणपः पातु ईशान्यामीश नंदनः।
ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु। उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु वायव्यां वरदः प्रभु। उदीचां गणपः पातु ईशान्यामीश नन्दनः। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठे नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राचां रक्षतु हेरम्भाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीचां वक्रतुण्डस्तु।